ॐ श्रीसङ्कटनाशनगणेशस्तोत्रं ॐ श्रीगणेशाय नमः ॐ गं गणपतेय नमः ॐ प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुःकामाध्यसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं फालचन्द्रञ्च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु जगजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पटेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्याद्धि लभते विद्याम् धनाभते धनं पुत्राद्धि लभते पुत्रान् मोक्षाद्धि लभते गतिं जपेद्गणपतिस्तोत्रं षड्भिर्मासैः फलम् लभेत् संवस्तरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशत्या गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनाशनं नाम गणेशस्तोत्रं सम्पूर्णम्